इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। अथ वार्ताः। 12 राज्येषु केन्द्रशासित प्रदेशेषु च निर्वाचनसूचीनां विशेष घन पुनरीक्षणस्य द्वितीयचरणस्य आरम्भः अद्यारभ्य भविष्यति। सूच्याम् अंडमान निकोबार द्वीपाः, लक्षद्वीपः, छत्तीसगढ़, गोवा, गुजरात, केरल, मध्यप्रदेश, पुडुचेरी, राजस्थान, तमिलनाडु, उत्तरप्रदेश, पश्चिमबंग इत्येतानि राज्यानि केन्द्रशासित प्रदेशाः च अन्तर्भवन्ति। ह्यः नवदिल्लीनगरे वार्ताहरान् सम्बोधयन् मुख्य निर्वाचनायुक्तः ज्ञानेशकुमारः SIR इत्यस्य द्वितीयचरणस्य कार्यक्रमस्य घोषणां कृतवान्। सः अवदत् अस्य पुनरीक्षणस्य उद्देश्यं निर्वाचनसूच्याः अधिकाधिकक्रमेण पारदर्शिकीकरणं तथा च त्रुटिरहितीकरणं च वर्तते। असौ प्रोक्तवान् यत् SIR इत्यस्य द्वितीयचरणे 49 कोटि मतदातारः अन्तर्भवन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्लीनगरे भारतमण्डपे अन्ताराष्ट्रिय सौरघटबन्धनस्य सभायाः 8मसत्रस्य अवसरे मुख्यभाषणं करिष्यति। नवीकरणीय ऊर्जामन्त्री श्री प्रह्लाद जोशी अपि अद्य अस्मिन् उद्घाटनसत्रे सम्बोधनं करिष्यति। चतुर्दिवसीय वैश्विक कार्यक्रमे 24,100 देशाः विश्वस्य 40तः अधिकाः मन्त्रिणः च अस्मिन् भागं गृह्णन्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी श्वः मुम्बईनगरे द मेरिटाइम लीडर्स कॉन्क्लेव इत्याख्यं सम्मेलनं सम्बोधयिष्यति। अस्मिन् अवसरे सः ऐषमः भारतस्य समुद्रीय सप्ताहस्य वैश्विक समुद्रीय CEO मञ्चस्य अध्यक्षताम् अपि करिष्यति। प्रधानमन्त्रिणः सहभागिता समुद्रीय अमृतकालदृष्टिः 2047 इत्यनेन सह संगतस्य महत्वाकांक्षां भविष्योन्मुखस्य समुद्रीय परिवर्तनं प्रति च तस्य गहन पुनर्प्रतिबद्धतां प्रतिबिम्बयति। अस्मिन् आयोजने 85तः अधिकाः देशाः 1,00,000 प्रतिनिधिभिः सह 50,300तः अधिकाः अन्ताराष्ट्रिय वक्तारः च भागं गृहीष्यन्ति। विदेशमन्त्री डॉ S जयशंकरः वैश्विक शान्तिस्थिरतायाः च कृते आतंकवादः बृहत्तमासु बाधासु अन्यतमः इति बोधयन् उक्तवान् यत् आतंकवादस्य विरुद्धं विश्वेन शून्यसहिष्णुता प्रदर्शितव्या। ह्यः मलेशिया देशस्य कौलालम्पुरनगरे 20तमं पूर्व एशिया शिखर सम्मेलनं सम्बोधयन् मन्त्री एतदवदत्। डॉ जयशंकरः अवदत् यत् आतंकवादस्य विरुद्धं स्वरक्षायाः अधिकारः सर्वोपरि वर्तते तथा च सः वैश्विकसमुदायम् आतंकवादस्य विरुद्धं सामूहिकरूपेण कार्यं कर्तुं च आग्रहं कृतवान्। केन्द्रीय कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहानः ह्यः तेलंगाना, ओडिशा, महाराष्ट्र, मध्यप्रदेशेषु ऐषमः खारिफ ऋतोः कृते 15,000 कोटि रूप्यकाणां क्रययोजनाम् अनुमोदितवान्। कृषि कृषक कल्याण मन्त्रालयेन विज्ञप्तौ उक्तं यत् प्रधानमन्त्री अन्नदाता आय संरक्षण अभियानस्य तथा च मन्त्रालयस्य अन्य योजनानाम् अन्तर्गतस्य उच्चस्तरीय संगोष्ठिषु एतानि अनुमोदनानि प्रदत्तानि। संयुक्त अरब अमीरातस्य भूसेनानायकः मेजर जनरल यूसुफ मायूफ सईद अल हल्लामी इत्याख्यः भारतस्य आधिकारिक यात्रायाम् अस्ति। रक्षामन्त्रालयेन उक्तं यत् अस्य भ्रमणस्य उद्देश्यं विशेषतः सेनायाः प्रशिक्षणे, क्षमतावर्धने, रक्षा प्रौद्योगिक्यां च द्विपक्षीय सैन्य सहकार्यस्य सुदृढीकरणं तथा च सहकार्यस्य नूतनक्षेत्राणाम् अन्वेषणं च वर्तते। भारतीय ऋतुविज्ञान विभागेन केरलस्य 6 मण्डलेषु महतीतः अत्यन्तं प्रचण्डवृष्टेः ऑरेंज अलर्ट इति नारंगवर्णीय सञ्चेतना प्रख्यापिता। पूर्वं कोचिकोड, कन्नूर, कासरगोड च ऑरेंज अलर्ट इत्यस्मिन् समाविष्टाः आसन्। अधुना एर्णाकुलं, त्रिशूर, इडुक्की मण्डलानि अपि समाविष्टानि सन्ति इति वार्ताः।